अन्तर्जालीय समस्या मध्ये मध्ये भवति। चलतु। तु कथनस्य आशयः एवम् अस्ति यत् जनानां भाषणं भवति किन्तु कार्यं न भवति। भाषण बहुत देंगे कि ये करना चाहिए वो करना चाहिए, किंतु करते नहीं है न। संस्कृत अस्माकं दायित्वं भवति, अस्माकं व्यवहारः कीदृशः। लोग संस्कृत पढ़ रहे हैं तो आपसे अपेक्षा करते हैं कि आप संस्कार युक्त रहें ना, आप कोई ऐसी त्रुटि ना करें जिससे समाज में गलत संदेश जाए। एतत् दायित्वं भवताम् अस्ति न, अस्माकं, भवतां कि अस्माकम् अस्ति। अतः सर्वेषां व्यक्तिगतं जीवनं भिन्नं भवति, समस्याः भवन्ति, किन्तु तथापि नाम चरित्रम् अस्माकं स्वभावः सम्यक् स्यात् सर्वैषाकम्। अहं तु स्वपरिवारस्य अपेक्षया अन्यत्रैव स्वपरिवारं मन्ये। यथा अरुण महोदयः गतवान्, मेलनं कृतवान्, तु परिवारवत् एव, नाम दादाजी वदेवस्ति मम बाबा। एवं स्नेहपूर्वं सर्वे आचरन्ति, न जाने किमर्थं परिवारवदेव, नाम यथा परिवारे भवति तथैव स्नेहः भवति। अनन्तरं महोदयेन साकं मेलनं कारितवान्, डॉक्टर शालिग्राम त्रिपाठी महोदयः, GIC मध्ये प्रवक्ता अस्ति। महोदयः अपि समीचीनः, नाम तस्य अपेक्षया तस्य महोदयस्य पुत्र्यौ यौ स्तः खुशी माण्डवी, तयोः साकं मम अधिका रुचिः। महोदय वदति, नाम महोदयस्य पत्नी, अंकल बोलिए, चाचा कहिए, किन्तु ते भैया भैया इति वदन्ति। अहमपि ममापि तदानीं तन्काले तु पुत्रः अपि नासीत् महोदयस्य, तु बहु इच्छा भवति स्म न, नाम इदानीं ततः तदारभ्येव या कियत् सरलं व्यक्तित्व त्रिपाठी महोदय। हाँ, महोदयस्य तु पत्नी इतोपि, नाम महोदयः भवति वा व्यस्तः भवति अथवा अन्यत् किमपि, किन्तु पुत्रौ अपि प्रोफेसर अस्ति, तत् न प्रवक्ता अस्ति GIC मध्ये, लेक्चरर्। तु कथनस्य आशयः अत्र वृत्तिः आवश्यकी नास्ति। अहं बहून् पश्यामि, येषां स्वभावः बहु अस्ति। इदानीं प्रयागराजे एव बहवः सन्ति, केवलं नाम न स्वीकरोमि, केवलं न जाने किं तेषां कर्म, पूर्वकृतकर्म किम् आसीत्, अथवा अस्मिन् वर्षे सम्भवतः तदानीन्तनकाले सम्यक् प्रयत्नं न कृतवन्तः तदर्थम्, अथवा किं जातं, किन्तु तेषां न अभवत्, वृत्तिं न प्राप्तवन्तः, किन्तु स्वभावः बहु सरलः सम्यक् अस्ति। बहवः जनाः तत्र किं कुर्वन्ति, तेषां अहं चिन्तयामि संघटने बहु किमपि कार्यं कृतवन्तः, किन्तु संघटनस्य स्थितिं पश्यामि, प्रायः यः कार्यं न करोति, चाटुकारितां करोति, पादस्पर्शनं करोति अधिकं, सत्यं, तस्यैव इदानीं सः एव अग्रे अस्ति। बहवः इदानीं तु तत् वक्तुं न इच्छामि सार्वजनिकपटले, यतोहि लैव् अपि भवति, रिकार्डिङ्ग् अपि भवति, तादृशाः केचन अनुयायिनः अपि सन्ति, किन्तु पश्यामि बहवः सन्ति स्वधर्मे, इच्छन्ति यत् मम कार्यं करोतु, मम सहायतामपि करोतु, मम अनुयायी भवतु। अरे मम हिंदू धर्मे किं नास्ति, सर्वमपि अस्ति समीचीनं, भवान् मम धर्मं स्वीकरोतु, आगच्छतु मम सनातन धर्मे। तु सनातन नाम एव अस्ति न, अनादिकालात् यस्य अन्तः न भवति न, निरन्तरता सत्, सत् इत्युक्ते चिरकालात् यदस्ति, इदानीं पर्यन्तं सत् नाम ब्रह्मणः नाम, तु इदानीं पर्यन्तं यदस्ति तत् सर्वं तु स्वधर्मे निधनं श्रेयः परधर्मो भयावहः। अस्माकं धर्मे तु कस्यापि अवमानना नास्ति,
सर्वेषां सम्माननम् अस्ति, किन्तु अन्ये न कुर्वन्ति। अब न पश्यामि हम, न जाने किम् अभवत् ब्राह्मणानां, न ब्राह्मणेभ्यः बहवः द्रुह्यन्ति क्रुध्यन्ति, न जाने किं कृतवन्तः। मम तु स्वभावः, हम प्रायः केवलं ममैव न, ये सन्ति मम मित्राणि अथवा अन्ये, सर्वैः साकं मम एकः गुरुः एस्सी आसीत्, तस्यापि पादस्पर्शनं करोमि स्म, यथा अन्यैः साकं। तो कदापि एवम् अहं न अनुभूतवान् यत् बहवः नाम द्रुह्यन्ति तथापि तेषां सम्माननं करोमि स्म, अन्येपि तथैव कुर्वन्ति स्म। किन्तु इदानीं पश्यामि, न जाने किं कृतवन्तः जनानां मस्तिष्के, ये ब्राह्मण हैं मतलब सबके द्रोही हैं, इनका विरोध करना है, हाँ ये छत्री हैं, नाम तत्र भेदं कारयित्वा परस्परं कलहं कारितवन्तः। और हम लोग हैं कि वही मान करके झंडा उठा करके, नेताओं का क्या है, उनको तो अपने जीत से मतलब है, देश का क्या होगा और लोगों का क्या होगा हमसे नहीं मतलब। हाँ, स्वयमेव तु प्राप्नुवन्ति वृत्तिं सेवानिवृत्तं यावत् भवति। आवश्यकं नास्ति आवश्यकं नास्ति यत् वृत्तिं कृत्वा एव देशाय बहवः अस्माकं तदर्थमेव तेषां नामोच्चारणं भवति, किन्तु अधिकं कार्यं न कर्तुं शक्नुमः। संस्कृतं पठामः, सामाजिकं केनापि सह वार्ता चलति स्म, तो उक्तवान् यत् केवलम आप पढ़ाई कर लिए, अच्छे पदों पर हो गए, तो इसका ये मतलब नहीं कि आपका व्यवहार भी वैसा होना चाहिए, सामाजिकता भी वैसी होनी चाहिए ना। आप स्वयं जागरूक हो, दूसरों को भी करो ना। स्वयं तु जागरूकः अस्ति किन्तु अन्यान् न करोति, स्वयं सम्माननम् इच्छति किन्तु अन्येषां सम्माननं न करोति। अस्माकं यथा तत्र इच्छा भवति तथैव अन्यैः साकं तु व्यवहारः करणीयः, तदा तु सम्माननं भविष्यति। भवतु यदा कदा मम उद्गारः आगच्छति, महोदयस्य गृहं गतवान्, बहु प्रसन्नताम् अनुभूतवान्। इतोपि अद्य किं नाम, एक निमेष नाम पश्यामि। हाँ, सुरभि पांडे महोदयायाः अद्य जन्मदिनाङ्कः, अतः महोदयायाः कृते जन्मदिनाङ्कस्य हार्दिक्यः शुभकामनाः। भवन्तः अपि दातुं शक्नुवन्ति। मम पक्षतः अपि मम पक्षतः दिनाङ्कस्य शुभकामनाः। भवतां ध्यान स्मरणे स्यात् यत् जन्मदिनं न, बर्थडे नहीं। हाँ, जन्मदिनाङ्कः अस्ति, बर्थ डेट अस्ति। डे तु प्रति सप्ताहे आगच्छति, डेट आगच्छति मासे, तु जन्मदिनाङ्कः अस्ति, दिवसः नास्ति। अतः महोदयायाः कृते जन्मदिनाङ्कस्य हार्दिक्यः शुभकामना। सबको मेरा प्रणाम, बड़ों को प्रणाम और धन्यवाद, दिल से आभार। ये सबको मेरा प्रणाम किमस्ति, संस्कृते वदतु, अशुद्धमेव वदतु, किन्तु सर्वेभ्यो प्रणमामि। हाँ, प्रणमामि कि हाँ, प्रणमामि इति आप वदिष्यन्ति तदैव तु अहं बोधयिष्यामि, किं भविष्यति। अत्र नम धातुः न, तत्र एवं नास्ति नमः प्रयोगे चतुर्थी, तत्र किं नमः स्वस्ति स्वाहा स्वधा अलम वशक् योगाच्च, एतेषां योगे चतुर्थी विभक्तेः प्रयोगः भवति न। सर्वेभ्यो नमो नमः, किन्तु नमामि प्रणमामि अत्र द्वितीया विभक्तिः भविष्यति न। तर्हि सर्वान् प्रणमामि, सर्वान् नमामि, भवन्तं नमामि, भवतीं नमामि। द्वितीया विभक्ति, द्वितीया। धन्यवाद। एकः श्लोकः अस्ति महोदय पक्षतः, इदानीं गायामि। गायतु।
दीर्घायुरारोग्यमस्तु सुयशः भवतु विजयी भवतु जन्मदिन शुभेच्छा दिवसस्य कोटिशः शुभकामना सुदिनं सुदिना जन्मदिनं त्वं भवतु मंगलम जन्मदिनं चिरंजीव कुरु कीर्तिवर्धनम चिरंजीव कुरु पुण्यवर्धनम विजयी भवतु सर्वत्र सदा सर्वदा जगति भवतु तव यशः। चलतु पर्याप्तम। नमामि नमामि। बहुत बहुत धन्यवाद महोदय। बहुत बहुत धन्यवाद नहीं, बहुशः धन्यवादाः। किं महोदय? मम गृहे अधुना मम अर्धाङ्गे जन्मदिवस। ओ अस्तु तर्हि यस्य कस्यापि जन्मदिवसः न अग्रे भविष्यति अथवा अद्यस्ति अथवा अभवत्, सर्वेषां कृते जन्मदिनाङ्कस्य हार्दिक्यः शुभकामनाः। चलन्तु। प्रिया महोदय किमपि वक्तुम् इच्छति स्म? महोदय किम् अहं गायामि लघुगीतं? न, इदानीं भवती गास्यति चेत् इतोपि सम्यक्। मम पाठ्यक्रमः सर्वतः पृष्ठे। शशाङ्क महोदय कृपया म्यूट् भवतु। अच्छा, नमो नमः महोदय। नमो नमः महोदय। धन्यवादः। जन्मदिन की शुभकामनाएं। ठीक है, ठीक केक लाइए ना। अस्तु, चलतु। तर्हि सर्वेभ्यः अपि यदि येषाम् अग्रे भविष्यति, येषाम् अभवत्, तेषां सर्वेषामपि कृते जन्मदिनाङ्कस्य हार्दिक्यः शुभकामनाः। इदानीं पाठ्यक्रमं प्रति आगच्छामः। नाम पाठ्यक्रमं विना सम्यक् कार्यं न भविष्यति। तो आगच्छामः किं किं पठितवन्तः, किम् अद्य पठनं। यतोहि मम पाठ्यक्रमः सर्वतः पृष्ठे, कदापि पूर्णतां न गच्छति, अर्धमपि समाप्तं न भवति। प्रथमस्तरस्य तु किञ्चित् गच्छति, किन्तु द्वितीयस्तरे भाषणम् अधिकं ददामि। अहमपि किञ्चित् अधिकम् अभ्यासं कारयितुम् इच्छामि, यतोहि द्वितीयस्तरे किमस्ति, प्रौढाः भवन्ति। तर्हि तत्र प्रौढाः भवन्ति, अनेन किम् इत्युक्ते भवन्तः अधिकाधिकम् अभ्यासं कुर्वन्तु। स्वयमेव किञ्चित् बोधः एव आवश्यकः, अन्यत् तु भवन्तः करिष्यन्ति एव। चलन्तु। तर्हि हलन्ताः नपुंसकलिङ्गशब्दाः, ते तस्य समापनं कारणीयम्, अतः शीघ्रं शीघ्रं हलन्ताः नपुंसकलिङ्गशब्दाः के इति पश्यामः। जगत् कर्मन् पयस् मनस् हविष् यशस् धनुष् चक्षुष् व्योमन् नामन् चर्मन् इत्यादयः शब्दाः हलन्ताः नपुंसकलिङ्गशब्दाः सन्ति। अत्र रूपाणि कथं चलन्ति, एतेषां हलन्तशब्दानां रूपाणि तत्र अन्येषां नाम अजन्तशब्दानाम् अपेक्षया किञ्चित् भिन्नं चलति। यथा जगत् जगति जगन्ति, जगत् मध्ये हलन्तकार हलन्त न, अनन्तरं दीर्घ इकारं कुर्मः, जगत् जगति, अनन्तरं जगन्ति, यथा पठन्ति भवन्ति लिखन्ति खादन्ति न, ह्रस्व इकारान्तः अस्ति, जगन्ति न जगन्ति। कर्मन् इत्यस्य रूपं पश्यामः चेत् अत्र किमस्ति, कर्मन् अपि कर्मन् नकारान्तः, तर्हि नकारस्य लोपः भवति, अनन्तरं केवलं कर्म इति अवशिष्टं पदं भवति। नपुंसकलिङ्गे विसर्गयुक्तं पदं न भवति। कुत्र भवति, केवलं यत्र सकार हलन्तयुक्तं पदं भवति, यथा पयस् यशस् धनुष् मनस्, अत्रैव विसर्गः भविष्यति, अन्यत्र सर्वत्रापि विसर्ग न भविष्यति। यथा कर्म, कर्मनिति पदस्य नामन् नाम न, बहवः वदन्ति मम नामः, नामः न,
नामनिति नपुंसकलिङ्गे। अतः न केवलं नाम, यथा हिन्द्यां तथैव दृश्यते। हिंदी अस्ति किन्तु अस्ति संस्कृतम्। अतः कर्म कर्मणि कर्माणि, अत्र जगत् जगति जगान्ति न भविष्यति, न जगत् जगति जगन्ति। नकारान्त मध्ये आगच्छामः चेत् कर्म कर्मणि कर्माणि। अत्र पुनः नकारान्ते एव अस्ति नाम नामनि नामानि। अत्र पश्यन्तु, जगत् इति शब्दं त्यक्त्वा अन्यत्र सर्वत्रापि मध्ये दीर्घः अभवत्, ततः परं ह्रस्व अस्ति। यथा कर्माणि, कर्मणि न कर्माणि, पयांसि न, अत्रापि आकारान्तः यशांसि, यशस् इत्यस्य न। अनन्तरं धनुष्, धनूंसि, धनु अस्ति अतः अत्रापि दीर्घः वर्णः धनूंसि। मनस्, मनांसि। तर्हि अत्र इत्युक्ते पयस् यशस् धनुष् मनस् एतेषां रूपाणि समानमेव सन्ति। उसको आप देखिए कि कौन कहाँ है ना, उस आधार पर आप जब रखेंगे तो सम्यक अवगमनं भविष्यति। इदानीं यथात्रापि पश्यामः, यथा दधि, वारि, अक्षि, अस्थि, शक्ति एतानि पदानि कीदृशानि सन्ति? नपुंसकलिङ्गशब्दानि। हलन्त तु सन्ति, इकारान्तमपि अस्ति, किन्तु नपुंसकलिङ्गकारान् अत्र दधिः न भवति, न वारिः न भवति, अक्षिः न भवति, अस्थिः न भवति, न शक्तिः न भवति। तर्हि अत्र भवन्तः यथा माता दधि मथ्नाति, अत्र दधि वारि अक्षि अस्ति शक्ति दधि अक्षि वारि इत्यादि अन्यानि इतोपि पूर्वं यथा पद दृष्टवन्तः एव। यशस् न इत्यस्य यशः नाम धानुः मनः पयः कर्म जगत् इत्यादिकम् एतान् पदान् स्वीकृत्य एकम् एकं वाक्यं वदन्तु। महोदय, शक्ति शब्दस्य अर्थः कः अस्ति? शक्ति। कश्चित् जानाति? पूर्वतनकक्षायां यः आसीत् स्मरणे न। किं? जंगा तो नहीं। जंघा तो नहीं, किमर्थम्? तर्हि किमस्ति? पश्यन्तु, वाक्यं पश्यन्तु। दुर्योधनस्य शक्ति भग्नम् अभवत् न। भीमः किं कृतवान् आसीत्? हड्डी न, जांघ, जंघां त्रुटितवान् आसीत् न, कि जिस बताया था इसी जंघे पे बैठाऊंगा द्रौपदी को, तो उन्होंने प्रण किया था, है ना, इसी जंघा को मैं तोड़ूंगा तुम्हारे। किंतु गदा युद्धे तथा न भवति। गदा युद्ध में कमर के नीचे प्रहार नहीं किया जाता है, जो प्रहार करना है कमर के ऊपर, किंतु प्रतिज्ञा आसीत् अतः तथा कृतवान्। अनन्तरम् आगच्छति बलरामः, तो क्रुद्धः अभवत्। ये क्या है? तो श्री कृष्ण जी समझाए, ज्यादा गणित न बताइए। हाँ, एतेपि बहुगणित शास्त्रं पठितवन्तः, बहु किमपि कृतवन्तः। अतः भवान् इतः गच्छतु, इदानीं पुनः यात्रां करोतु। तो शक्ति इत्युक्ते जंघा। धन्यवादः। हाँ, तो इदानीं नपुंसकलिंग पदान् स्वीकृत्य एकम् एकं वाक्यं वदन्तु। कः वदिष्यति आरम्भे? शिक्षा नायक। अहं भवतः नाम जानामि। अस्तु। इंदिरा कृष्णन महोदया। मम मित्रं
अद्य आगतम् मित्रम् आगतम् सम्यक् अकारान्त नपुंसकलिङ्ग शब्दः न समीचीनम् आम् पार्वती महोदय अस्ति दृढम् अस्ति अस्ति दृढम् अस्ति अस्तु समीचीनम् अरुण तिवारी महोदय धनुः तीक्ष्णम् अस्ति धनुः पश्यन्तु अत्र तीक्ष्णा कथं न यतोहि नपुंसकलिङ्गम् आम् अतः तीक्ष्णम् सम्यक् भवति आ? तथा उक्तं महोदय हा धनुः तीक्ष्णम् अस्ति आम् आम् समीचीनम् उत्तमम् अग्रे रीता सिंह महोदय मम कर्मणि उत्तमम् अस्मि कर्मणि न कर्माणि कर्माणि अथवा उत्तमम् द्विवचने वदति चेत् समीचीनं कर्म कर्मणि कर्माणि तो आपके दो कर्म यदि उत्तम है तदा तु समीचीनम् नहीं सर्वाणि कर्माणि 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 हाँ तर्हि कर्माणि वदतु अन्यथा मैं तो समझूंगा दो ही कर्म ठीक है बाकी सब उत्तमाः या उत्तमानि नहीं होगा फिर मम अपि उत्तमम् अस्मि उत्तमम् अस्मि किमर्थम् अच्छा हाँ उत्तमम् अस्ति अस्ति मम कहा महोदय मम अच्छी हाँ तो मेरी अक्षि मेरी आँख न किम अस्ति उत्तमम अस्ति उत्तमम अस्मि नहीं मम के साथ अस्ति अहम के साथ अस्मि तो आंखें तो दो होंगी ना हाँ महोदय तर्हि अक्षि इति वदतु स्तः मम अक्षि सम्यक् स्तः उत्तमे स्तः समीचीने स्तः अब मान लीजिए किसी की एक आंख हो तो बोल सकते हैं ना चलतु अंजलि महोदय हरिणस्य अक्षि सुन्दरम् अस्ति कस्य अक्षि हिरणस्य हिरणस्य हरिणस्य हिरणस्य तो प्रथमं वारं शृण्वन् अस्मि तो हरिणस्य वदतु न हिरणस्य भवती वदति वदामि महोदय अच्छा मन्ये अहमेव दोषयुक्तं श्रुतवान् चलतु चारुलता महाराणा महोदय वारिणा विना भुवनं न चलति वारिणा बालकस्य मनः चञ्चलस्ति किम बालकस्य मनः चञ्चलः अस्ति बालकस्य मनः अच्छा बालकस्य मनः चञ्चलम् अस्ति आम् मनः तु सर्वेषां बालानां किमर्थं बालानां तु किञ्चित् समीचीनं भवति यावत् ज्येष्ठाः भवन्ति तावत् चञ्चल मनः भवति हाँ सीमा महोदय मयूरस्य वाणी मधुरम् मयूरस्य वाणी मधुरा मधुरा मयूर वाणी अस्ति न वाक् अतः स्त्रीलिंगे वाणी प्रिया महोदय परीक्षा पूर्वं मम माता मां मधुरं दधि ददाति परीक्षातः पूर्वं परम योगे पंचमी परीक्षातः अथवा परीक्षायाः पूर्वं माता मह्यम ददाती है ना तो मह्यम किसके लिए ददाती मह्यम दधि ददाती मेरे लिए दही देती है मुझको नहीं हिंदी पर समझ मुझको दही देती है ना मह्यम दधि ददाती कस्मै ददाति प्रश्न भवति न अथवा कस्यै ददाति तो यथा अन्यस्मै ददाति तथैव मह्यम ददाति मेरे लिए देती है ना आनंद कुमारी कैप्टन महोदय जी महोदय श्री कृष्णस्य धनुः नाम सारंगः अस्ति श्री कृष्णस्य धनुः नाम न
धनुः यतोहि अत्र षष्ठी विभक्ति भविष्यति धनोः नाम धनुष्कानाम् अथवा धनुनां वदतु। आम् आं महोदय धन्यवादः। एकं सत्यं वाक्यम् अहं वदामि। मम दक्षिणपादस्य अस्ति 25 वर्ष पूर्वं भग्नं जातम्। सम्यक्, उत्तमं वाक्यं। सत्यं भग्नं जातं महोदय। हाँ तु अहं न वदामि यत् समीचीनं नास्ति, अहं तदर्थमेव उत्तमं वाक्यं वदामि, न तु उत्तमं कार्यम्। हाँ, चारुलता महोदया उक्तवती। आं महोदय। अस्तु, कः कः अवशिष्टः इदानीं? पश्यामि, मीना महोदया नाम न स्वीकरोमि चेत् न वदिष्यति किम्? हस्त दिखा नहीं पाती हूँ, यहाँ नहीं है वो चित्र। क्या करूं? वो हस्त दर्शाते हैं ना, हस्त दर्शाते हैं, वो चित्र ही नहीं है फोन में। मैं क्या करूं, अचानक गायब हो गया। अच्छा, 3-4 दिन से बहुत मेहनत कर रही हूँ, नहीं आ रहा है। तो एक बार आप गूगल मीट डिलीट करके फिर से डाउनलोड करिए। गूगल में क्या करना? डिलीट करके फिर से डाउनलोड करिए। ओके, अभी नहीं, अब अभी पढ़ लीजिए, कक्षा के बाद करिएगा रिसर्च। महिला परिवार। अरे कः एव वदेत् पूर्वं मीना महोदया समापयतु। महिलाः परिवारस्य करोडरज्जु इव सन्ति। महिलाः परिवारस्य कृते करोडरज्जु इव सन्ति। करोडरज्जु किम् अस्ति? स्पाइनल कॉलम। करोड वदति किम्? अहं चिन्तयन् करोड़ इति कोटि विषये तु न वदति, करोड़ों रीढ़ की हड्डियां हैं, अहम एवं चिंतितवान्। करोनो। अच्छा, करोनो। नो अहं पृच्छामि। अहम अवगतवान् एव न, तर्हि कथम् अहं वदिष्यामि। करोनो अथवा करोना। एतत् शब्द अस्ति हिन्द्यां। यथा हिन्द्याम् अस्ति करोना, तथैव भवती वदति करोनो। करो इति हिन्द्याम्, अनन्तरं नो आंग्ले। स्पाइनल कॉलम हिंदी, मराठी, गुजराती भाषा में उसे करोड़रज्जु बोलते हैं। अस्तु, तर्हि अब करोड़रज्जु एव, करोड़ इति रज्जुः। महिलाः मेरुरज्जु। अच्छा, मेरुदण्डः इति विषये वदति। मेरुदण्ड इव। अस्तु, चलतु। अन्यः प्रिया महोदया भवती उक्तवती, प्रिया श्रीवास्तव। महोदय मेरे को मेरा वाक्य समझ में नहीं आया था कि हम उसमें एक अनुजा अस्ति, एका वदति न संस्कृत में बोलो। मह्यं किमर्थं प्रयोगम् अस्ति महोदय? कुत्र? मेरे लिए देती है ना, मुझको नहीं देती हैं, मेरे लिए। किसके लिए देती हैं? कस्मै ददाति दानार्थे चतुर्थी ही। जहाँ दान दिया जाता है वहाँ चतुर्थी विभक्ति का होता है। चतुर्थी कहाँ होगी? जिसको दिया जाता है। जो देता है वो नहीं, जो लेता है, ठीक, उनको चतुर्थी कर देंगे, और जो देता है वो प्रथमा में हो जाएगा। कहे देने वाला फर्स्ट और लेने वाला चौथे स्थान पर जाए। अधुना ज्ञातवती? देने वाला नंबर 1। ये मतलब ये अंतर है हिंदी भाषायाम और संस्कृत भाषायाम में, ये प्रयोग के लिए अंतर। अब अंतर है कि हिंदी वाले गलत बोलते हैं क्या? कैसे पता चलेगा? अंतर है कि लोग गलत बोलते हैं। यथा राष्ट्रीय न, तो मूल शुद्ध शब्द अस्ति राष्ट्रीय, किंतु सर्वत्र राष्ट्रीय एव लिखितं भवति। हिन्द्यां तु प्रचलितं, संस्कृते अपि बहवः लिखन्ति राष्ट्रीय, किन्तु समीचीनं नास्ति। अन्तर्कुर्वन्तुम् इच्छन्ति चेत् अन्तर्राष्ट्रीय अथवा अन्ताराष्ट्रीय।
ढ्रा लोपे पूर्वस्य दीर्घोण इति सूत्रेण। आं महोदय। चलतु अन्यः कः कः विशिष्टः? धापु चौधरी आगच्छति वदति न भवति? आं महोदय। महिला दधि मथनाति। महिला दधी मथनाति, ऊपर अस्ति माता को हटा के महिला कर दिए, हो गया। बहुत चतुरा अस्ति भवती। तावत् एकम् इतोपि वाक्यं चिन्तयतु। मयूरी पाटिल महोदय भवती वदतु वाक्यम्। दुर्योधनस्य मतिः सम्यक् नास्ति। दुर्योधनस्य मतिः सम्यक् नास्ति अथवा सम्यक् न आसीत्। सुमित महोदय, सुमित ठाकुर महोदय। चलतु अन्ये न वदिष्यन्ति मन्ये। लता महोदय। आं महोदय वदामि। वारि पर्वतः वारि पतति। पर्वतः वारि पतति। वारि यानी जलम ना गुरुजी। हाँ, तेरी पर्वत से जब गिरेगा पृथक हो रहा है तो पंचमी। अच्छा अच्छा ना भवति ना। पर्वतात् तो वारि। तह नहीं लगा सकते। हाँ, तह प्रत्यय नहीं लगा सकते। तह भी लगा सकते हैं। पर्वततः, पर्वततः, कुतः? पर्वततः। आमां पर्वततः वारि पतति। सम्यक् अस्ति। आम्, समीचीनं। चलन्तु अद्य वयं सर्वनामवाचकानि विशेषणानि द्रक्ष्यामः। पठितुं यतोहि समयः तथा नास्ति, किन्तु केवलं बोधयामि। विशेष्यस्य यल्लिङ्गं तदेव विशेषणस्य। एकं यत्र सूत्रमस्ति अथवा श्लोकः अस्ति। यल्लिङ्गं यद्वचनं या च विभक्तिः विशेष्यस्य तल्लिङ्गं तद्वचनं सा च विभक्तिः विशेषणस्य। तर्हि यल्लिङ्गं जो लिङ्ग यल्लिङ्गं विशेष्यस्य भविष्यति तद एव लिंगम विशेषणस्य अपि भविष्यति। जो लिंग विशेष्य का होगा वही लिंग विशेषण का भी होगा। नाम यदि पुल्लिंगे अस्ति विशेष्यः तर्हि विशेषणम् अपि पुल्लिंगे भविष्यति। यदि स्त्रीलिंगे विशेष्यः तर्हि तस्य विशेषणमपि स्त्रीलिंगे। यदि विशेष्यः नपुंसकलिंगे तर्हि तस्य विशेषणमपि नपुंसकलिंगे भविष्यति। अत्र मन्ये कस्यापि बाधा न स्यात्, समस्या न स्यात्। अग्रे चलामः। यल्लिंगं यद्वचनं तदनन्तरं वचनम् एकवचनं द्विवचनं बहुवचनम्। अत्र संस्कृते त्रीणि वचनानि भवन्ति। यदि एकवचने विशेष्यः अस्ति तर्हि विशेषणमपि एकवचने, द्विवचने विशेष्यः तर्हि विशेषणं द्विवचने, बहुवचने विशेष्यः तर्हि विशेषणमपि बहुवचने। अतः विशेष्यस्य यद्वचनं तदेव वचनं विशेषणस्य अपि भवति। अतः यल्लिङ्गं यद्वचनं या च विभक्तिः विशेष्यस्य अग्रिमे आगच्छति विभक्तिः। तर्हि विभक्तिः यदि विभक्तिः प्रथमायाम् अस्ति तर्हि तस्य विशेषणम् अपि प्रथमायां भविष्यति। द्वितीयायाम् अस्ति विशेष्यः तर्हि द्वितीयायां विशेषणं भविष्यति। नाम क्रमशः एवं प्रथमा द्वितीया तृतीया चतुर्थी पंचमी षष्ठी सप्तमी संबोधने इति वयं कुर्मः। तर्हि यल्लिङ्गं यद्वचनं या च विभक्तिः विशेष्यस्य तल्लिङ्गं तद्वचनं सा च विभक्तिः विशेषणस्य। तर्हि मुख्य अवधेयाः विषयाः के? लिङ्गं, वचनं तथा च विभक्तिः न। तर्हि एतेषां ज्ञानं स्यात्। कस्मिन् लिङ्गे अस्ति पूर्वं ज्ञातवान्? पुल्लिङ्गे अस्ति। अनन्तरं वचनं किं? यथात्र अस्ति भवान् सः बालकः, भवान् बालकः अस्ति। बालकः इति पदेन ज्ञातवान्। कस्मिन् लिङ्गे? पुल्लिङ्गे अथवा स्त्रीलिङ्गे? पुल्लिङ्गे। तर्हि किं वचनम्? एकवचने अस्ति द्विवचने बहुवचने? एकवचने। तर्हि एकवचनस्य पुल्लिङ्गे एकवचने विभक्तिः का? प्रथमा विभक्तिः न। तर्हि प्रथमा विभक्तेः तत् शब्दस्य नाम सर्वनाम वाचकं विशेषणम् अस्ति। अतः तत् शब्दस्य पुल्लिङ्गस्य प्रथमा विभक्ति एकवचनम् इत्यस्य रूपं किं? सः। तर्हि भवान् सः बालकः अस्ति, आप वो बालक हैं न इति अभवत् न। तर्हि भवन्तः अत्र पूरयन्तु। भवान् बालकं जानाति। तं बालकं जानाति। भवान् तं बालकं जानाति।
भवान् बालकेन सह क्रीडति। तेन बालकेन सह क्रीडति। भवान् बालकाय पुस्तकं ददाति। भवान् तस्मै बालकाय पुस्तकं ददाति। अस्तु अस्तु, एकः वदेत्, कश्चित्। पार्वती महोदय वदतु। तस्मै अथवा तस्मै? अत्र बालकाय अस्ति पुल्लिङ्गे, चतुर्थी विभक्ति एकवचनम्, अतः पुल्लिङ्गे तत्शब्दस्य चतुर्थी विभक्ति एकवचनं। तस्मै स्त्रीलिङ्गे बालिकायै भविष्यति, तदा अत्र तस्यै पुल्लिङ्गे, अतः तस्मै। कथने तस्मै देवाय नमः अथवा कस्मै देवाय हविषा विधेम। किस देव के लिए हवन ये जो प्रस्तुत किया जा रहा है ना? हाँ, वैदिक ग्रंथे। तो यदा वयं ग्रंथं पठामः, यथा हम पूर्वमपि दर्शितवान् आसम्, ऐसा नहीं मैं भी रामायण या कोई ग्रंथ पढ़ना है तो उसमें विभक्ति प्रत्यय क्या है, कुछ नए शब्द मिले, नई धातु मिली तो उसको लिख लीजिए ना। तद्लिखन्तु तेन ज्ञानं भविष्यति, केवलम् अत्र पठनेनैव न, अतः लेखनमपि कुर्वन्तु। भाषणात् परं लेखनं न, अतः लेखनम् आवश्यकं। लेखनं विना किमपि कार्यं न भविष्यति। लिखन्तु, यत् पठन्ति तत् लिखन्तु। एकं बिन्दु यथात्र अस्ति सर्वनामवाचकं विशेषणं, तर्हि अधिकाधिकं भवन्तः तत्र पठन्तु न। चलन्तु, तर्हि भवान् तस्मात् बालकात् लेखनीं स्वीकरोति। हाँ, षष्ठी मध्ये नाम जाना। हाँ, सप्तमी भवान् बालके स्निह्यति। हाँ, तस्मिन् तयो तेषां। भवान् बालकयोः विश्वसिति। भवान् तस्मिन् बालके विश्वसिति। वाह, हो गया गड़बड़। जीएस चौधरी महोदय, भवान् वदतु वदतु। नमामि। अब अधुना वदिष्यति। तयोः बालकयोः विश्वसिमि। विश्वसिमि अथवा विश्वसिति? न न न न, अहं तयोः बालकयोः विश्वसिमि। अस्तु, समीचीनम्। अस्तु, इदानीं समीचीनं। यदि अहं तदा विश्वसिमि, अन्यः विश्वसिति। तयोः बालकयोः विश्वसिति। मम पुरतः द्वौ पुत्रौ स्तः न, एकः तत्र अस्ति, एकः तत्र अस्ति, एकः तत्र अस्ति, त्रयः पुत्राः सन्ति। तदर्थमेव पूर्वं वदति, द्वौ पुत्रौ स्तः, अनन्तरं त्रयः पुत्राः सन्ति, एकः अत्र अस्ति, एकः अत्र अस्ति, एकः तत्र अस्ति। अहं चिन्तितवान् दो से कैसे तीन जगह हो गए। हाँ, त्रयः पुत्राः सन्ति न, समीचीनम्। अतः मध्ये मन्ये भवतः भ्रमः सञ्जातः। न तु एकवचने द्विवचने बहुवचने अपि एवमेव भविष्यति। भवन्तः अत्र केवलं बोधनार्थम् अत्र अस्ति। मन्ये अद्य एतावदेव। स्त्रीलिङ्गे तथैव अस्ति। श्वः एतस्य समापनं कृत्वा वयम् अग्रे चलिष्यामः। एकं सुभाषितम् उक्त्वा विरमामि। कश्चित् पठितुम् इच्छति? पार्वती महोदय। काव्यशास्त्र विनोदेन कालो गच्छति धीमतां, व्यसनेन तु मूर्खाणां निद्रया कलहेन वा। अस्तु, रीता महोदय शीघ्रम्। काव्यशास्त्र विनोदेन कालो गच्छति धीमतां, व्यसनेन तु मूर्खाणां निद्रा कलहेन वा। सुमित ठाकुर महोदय। काव्यशास्त्र विनोदेन कालो गच्छति धीमतां,
व्यसनेन तु मूर्खाणां निर्दया कलहेन वा। निर्दया नास्ति महोदय, निर्दया तो दया रहितम हाँ बिना दया के नहीं करना है। तदर्थमेव संस्कृतस्य ज्ञानम् आवश्यकम्। एकमपि पदं त्यजन्ति चेत् अर्थस्य अनर्थं भविष्यति। काव्यशास्त्र विनोदेन, जिस क्रम से पढ़ें उसी क्रम से पढ़ें धीरे धीरे, ये नहीं काव्यशास्त्र विनोदेन कालो गच्छति धीमताम्, जहाँ ना है वहाँ धीरे कर दीजिए। अतः यद् जानन्ति यद् भवतां स्मरणे अस्ति तत्र अतः तथैव शनैः शनैः पठिष्यन्ति, तेनैव क्रमेण तेन आनन्दः अपि आगच्छति, अन्येषां श्रवणे अपि। अग्रे कः किं पदं कः शब्दः कः वर्णः तु तत् अपि ज्ञाने भवति। काव्यशास्त्र विनोदेन कालो गच्छति धीमताम्, व्यसनेन तु मूर्खाणां निद्रया कलहेन वा। चतुर्षु अत्र पादेषु समानः समयः स्वीकरणीयः। नहीं दो जल्दी कह दीजिए। काव्यशास्त्र विनोदेन कालो गच्छति धीमताम्, व्यसनेन तु मूर्खाणां निद्रया कलहेन वा। बाबा एवं पठन्ति संहिते इत्युक्ते यत् किम्? अनुष्टुप छन्दः अस्ति। अनुष्टुप छन्दः। हाँ अनुष्टुप सम्यक। तो काव्य शास्त्र विनोदेन, काव्य शास्त्र के विनोद के द्वारा ना, कोई कहे काव्य शास्त्र है और एक विनोद है वदन्ति ना, देख रहा है ना विनोद, बहु इदानीं प्रसिद्धम् अस्ति यूट्यूब मध्ये पंचायत श्री। तु काव्यशास्त्र विनोदेन तत्र सः विनोदः नास्ति अत्र न, विनोदः इत्युक्ते अत्र हासपरिहासः अपि नास्ति न, विनोदकणिका भवन्ति यथा। अत्र तेषाम् अध्ययनेन तेषां वार्तालापेन तस्मिन् विषये चर्चाकरणेन काव्यशास्त्र विनोदेन, नाम अब काव्य कहे तो काव्य ही पढ़ना है, गद्य न, गद्य विषय बहवः चिन्तयन्ति काव्य इत्युक्ते केवलं पद्यं न, गद्य पद्य युक्तं यद् भवति तत्सर्वं तु शास्त्रं काव्ययुक्तं शास्त्रं यदस्ति काव्यशास्त्रं तेषां विनोदेन तेषां चर्चया तेषां अभ्यासेन पठनेन कालो गच्छति धीमताम्, कहे काल चला जाता है। तो एक तो काल चला जाता है, काल मतलब एक होता है कल, कल चला जाए न, तो स्वः इत्यस्य कृते अपि कालः भवति। काल का करतः हो अवधि भाषायां वदन्ति काल, तत्र सः कालः नास्ति। द्वितीयः कालः अस्ति यमस्य वाचकः, कालः इत्युक्ते मृत्युः, सः अपि कालः नास्ति। अत्र कालः अस्ति समयः। काव्यशास्त्राणां विनोदेन धीमतां कालः गच्छति। अब इसमें जब एक एक पद का कर लेंगे, ये केवल जो अल्प विराम लगाया गया है केवल आपके रुकने के लिए लगाया गया है, वैसे श्लोक में अल्प विराम नहीं रहेगा। तु धीमतां कालः काव्यशास्त्र विनोदेन गच्छति। धीमतां बुद्धिमतां, बुद्धिमंत बुद्धि युक्तानां जनानां न, बुद्धिमतानां बुद्धिमान जनानां विदुषां विद्वानों का कालः समयः काव्यशास्त्र विनोदेन गच्छति, काव्यशास्त्र के अध्ययन में जाता है। व्यसनेन तु मूर्खाणां, कहे ये पता क्यों नहीं है, कहे तिष्ठतु अग्रे भो वदाम्यस्मि, रुको जरा सबर करो, तिष्ठ धैर्यं धर। व्यसनेन तु मूर्खाणां निद्रया कलहेन वा। ये मूर्खाणां मूर्ख जनाः सन्ति तेषां कालः। अब एक बार काल कह दिए समय बार बार काल काल नहीं चलाएंगे, अस्माकं शास्त्रे पद्धतिः अस्ति। मूर्खाणां कालः यः समयः भवति व्यसनेन, व्यसन दुर्व्यसनेन नाम भिन्नं किमपि नाम यत् समीचीनं कार्यं नास्ति तस्मिन् निद्रया अथवा निद्रां कुर्वन्ति, शयनं कुर्वन्ति अथवा कलहेन, या तो वो दुर्व्यसन में रहेंगे, लड़ाई झगड़ा यथा वदति एषः कलहेन, दुर्व्यसनेन यत् कार्यं न करणीयं तत् करोति, जुआ मद्यपदार्थानां सेवनं वा समीचीनं।
इतोपि अनंतरम निद्रया, निद्राम करोति ना। अब ये देखिए मूर्खों के 3 लाभ हैं इसमें। व्यसन से निद्रा है, कलह है, हाँ किम और काव्य शास्त्र विनोदा, विनोदा केवलम बुद्धिमता नाम जनानाम, अतः अत्रैव स्वीकुर्वन्तु, ये बड़ा शब्द है ना। 3 मिलकर के इस पे भारी नहीं हो पा रहे हैं। अतएव शास्त्रम पठन्तु, यत्किमपि सम्यक पठन्तु। चलन्तु शांति मंत्रम उक्त्वा विरमामः। शांति मंत्रम अद्य कस्य? शशांक महोदयस्य। नगरे नगरे ग्रामे ग्रामे विलसतु संस्कृत वाणी, सदने सदने जन जन वदने जयतु चिरं कल्याणी। सत्यशील सौंदर्य समीरा ज्ञान जला गति सारा, छल छल कल कल प्रवहतु दिश दिश पावन संस्कृत धारा। ओम सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुर्भाग् भवेत्। ओम शांति शांति शांति। नमो नमः महोदय। अस्तु सर्वेभ्यः शांति। केवलम सर्वे संत निरामयाः, भगवान उक्तवान् सभी संत लोग निरामय हों ना। तो सभी संत लोग कहें हम लोग भी होंगे। सामाजिकाः अपि भवेयुः। अस्तु अन्त सन्ताः एव किमर्थं सन्ताः अपि निरामयाः भवेयुः, किन्तु वयमपि भवामः। चलतु अन्य भवतां प्रश्नः तु नास्ति। धन्यवादः। प्रश्नः तु नास्ति कस्यचित्। महोदय एकः प्रश्नः अस्ति। एकः एव। नपुंसकलिङ्गे इकारान्त शब्दाः भवन्ति यत् तस्य विभक्तिः अपि इकारान्त स्त्रीलिङ्ग अथवा पुल्लिङ्गे एव चलति। न अवगतवान् भवती वक्तुं किमिच्छति, पुनः पृच्छतु। नपुंसकलिङ्गे नारी अक्षि हाँ अस्य रूपं नाम पुल्लिंग स्त्रीलिंगवदेव चलति अथवा अन्यत् न। तो भवती यथा तत्र दृष्टवती न, किंचित् भिन्नम् अस्ति। तत्र तेषाम् अपेक्षया पुल्लिंग स्त्रीलिंग शब्दानाम् अपेक्षया अत्र भिन्नरूपेण चलति। यथा मधु मधुनी मधूनि, मधु मधुनी मधूनि, प्रथमा द्वितीया एकमेव। यथा फलं फले फलानि, फलं फले फलानि, बहु सरलम् अस्ति। एक प्रथमा द्वितीया मध्ये भेदः नास्ति। ततः परं प्रायः पुल्लिंगवत् अथवा स्त्रीलिंगवत् चलति। तत्र शब्दानुसारं पश्यामः न कीदृशः सः शब्दः। रीता सिंह महोदय यथा भवति मधु मधुनी मधुनि, मधु मधुनी मधुनि, मधुना मधुभ्यां मधुभ्यां, मधुने मधुभ्यां मधुभ्यां। महोदय 2009 को क्या बोलेंगे संस्कृत में? नवाधिक-द्विसहस्रतम वर्षः। नवाधिक अथवा अधिक वदतु अथवा उत्तर वदतु, भवत्याः या इच्छा। महोदय दोबारा बोलना। नवाधिक द्विसहस्र तमः वर्षः। तमः अनेन समीचीनम्। और 1980 को 80 19 अथवा 900 80 900 19 अरे तदपि कर्तुं शक्नोति। 1900 तस्य अपेक्षया एतत् लिखतु।
नवशतोत्तर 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 एकसहस्र 1,000,000। चलो मैं और लिख के और आपको प्रेषित कर दूंगी, तब आप देखना महोदय सही है गलत है। हाँ किमस्ति सर्वम् अहमेव अन्येषामपि कक्षायां गच्छन्तु तत्रापि पश्यन्तु तत्रापि शिक्षकाः पाठयन्ति किञ्चित् मम कृते समयः भवेत्